स्यात् यजुर्वेदोच्छसूर्णे वामे कुलिशबाणस्थो बोधितो मङ्गलप्रदः गणनाथरविस्प्रः बृहस्पतिं पञ्चैतांसस्मर नित्यं वेदवाणीं प्रवर्तयेत् वेदा शिवा शिवो वेदो वेदाध्यायी सदाशिवः तस्मात् सर्वप्रयत्नेन वेदमेव सदा पठेत् देवदेवोत्तमदेवते सार्वभौमः अखिलाण्डकोटिब्रह्माण्डनायकः ऋषिगणवन्द्या सच्चिदानन्दात्मन् यजुर्वेदप्रियां यजुर्वेदसेवाम् अपधारयः श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीवेदपुरुषाय नमः श्रीगुरुभ्यो नमः हरि हरि ॐ जो न पृथिवीनो भवानृक्षरानिवेशानि जच्छानः शर्मसप्रदाः अप्स्वन् साधिष्ठवासो खाधीरानोर्ध्यासे गर्भे संजायसे पुनः अगतिजो मन्त्रः अगणिन्दोतं पुरोदधे अव्यवाहमुपब्रुवे देवान् आसादयाद्यः बातोऽप्पामानोऽप्पागन्धप्पाः सप्तविंशतिः ते अग्ने स्वामायुन्दस्ते अस्मिन् जावामा दधु जावाङ्गजामादो मत्यस्विना सोनिर्तावाते ताया जज्ञं मे वीक्षादम् तं पत्नी वीरानो अक्षयमदेवाः उतैर्भ्रातृभिरुतवा हिरण्यैः नाकं गृह्णानाः स्वप्रेतस्य लोके तृतीये पृष्ठे अधिरोचने देवाः समुद्रस्योऽसीनां वस्वार्णा द्राधातुनः शम्भोर्मायो भूरि भूराभिमाप्पाहि स्वाहा मारुतो मारुताङ्गणः शम्भोर्मायो भूराभिमाप्पाहि स्वाहा स्वाहा मस्यूरासे ध्रुव स्वन्